श्री सूर्य स्तोत्र। ओम श्री महागणाधिपतये नमः। ओम नमो भगवते आदित्यायाखिल जगतां आत्मस्वरूपेण कालस्वरूपेण चतुर्विध भूतनिकायानां ब्रह्मादिस्तंभ पर्यन्तानां अंतर्हृदयेषु बहिरपि च आकाश इव उपाधिना व्यवधीयमानो भवानेक एव क्षणलव निमेषावयवोपचित संवत्सरगणेन अपामादान विसर्गाभ्याम् इमां लोकयात्राम् अनुवहति। यदुहवाव विबुधर्षभ सवितरदस्तपत्यनुसवनम् अहरहः आम्नाय विधिनाम् उपतिष्ठमानानाम् अखिल दुरितं वृजन बीजावभर्जन भगवतः समभिधीमहि तपनमण्डलं य इह वाव स्थिरचरनिकराणां निजनिकेतनानां मन इन्द्रियासुगणान् अनात्मनः स्वयमात्मा अन्तर्यामी प्रचोदयति। य एवेवं लोकम् अतिकराल वदनान्धकार संज्ञा जगरग्रह गिलितं मृतकमिव विचेतनम् अवलोक्य अनुकम्पया परमकारुणिकः ईक्षयेव उत्थाप्य अहरहरनुसवनं श्रेयसी स्वधर्माख्यात्मावस्थाने प्रवर्तयति। अवनिपतिरिव असाधूनां भयमुदीरयन्नटति परित आशापालेः तत्र तत्र कमलकोशाञ्जलिभिः उपहृतार्हणः। अथः भगवन् तव चरणनलिनयुगलं त्रिभुवनगुरभिर्वन्दितम् अहम् आयातयामजुःकामः उपसरामीति। एवं स्तुतः स भगवान् वाजिरूपधरो हरिः यजुस्य यातयामानि मुनये दात्प्रसादितः। श्री सूर्य हृदय स्तोत्रं। व्यास उवाच अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मंत्रैस्तु विविधैः सौरे ऋग्यजुः संभवे उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः। ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परमं आपो ज्योतिरसोमृतं भूर्भुवस्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मिढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अंबिकापतये तुभ्यं उमायाः पतये नमः नमोस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यं आदित्याय नमोस्तु ते नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं
हिरण्मये गृहे गुप्तम् आत्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमं प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजायतये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यं मृषैसङ्घैर्निषेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य वह्निं विधिवत् जुहुयाज्जातवेदसम् ऋत्विक्पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। ॐ नमो भगवते आदित्यायाखिल जगताम् आत्मस्वरूपेण कालस्वरूपेण चतुर्विधभूतनिकायानां ब्रह्मादिस्तम्भपर्यन्तानाम् अन्तर्हृदयेषु बहिरपि च आकाश इव उपाधिना व्यवधीयमानो भवानेक एव क्षणलव निमेषावयवोपचित संवत्सरगणेन अपामादान विसर्गाभ्याम् इमां लोकयात्राम् अनुवहति यदुहवाव विबुधर्षभ सवितरदस्तपत्यनुसवनम् अहरहः आम्नाय विधिनाम् उपतिष्ठमानानाम् अखिल दुरितं वृजन बीजावभर्जनं भगवतः समभिधीमहि तपनमण्डलं य इह वाव स्थिरचरनिकराणां निजनिकेतनानां मन इन्द्रियासुगणान् अनात्मनः स्वयमात्मा अन्तर्यामी प्रचोदयति य एवेवं लोकम् अतिकराल वदनान्धकार संज्ञा जगरग्रह गिलितं मृतकमिव विचेतनम् अवलोक्य अनुकम्पया परमकारुणिकः ईक्षयेव उत्थाप्य अहरहरनुसवनं श्रेयसी स्वधर्माख्यात्मावस्थाने प्रवर्तयति अवनिपतिरिव असाधूनां भयमुदीरयन्नटति परित आशापालैः तत्र तत्र कमलकोशाञ्जलिभिः उपहृतार्हणः अथः भगवन् तव चरणनलिनयुगलं त्रिभुवनगुरभिर्वन्दितम् अहम् आयातयामजुः उपसरामीति एवं स्तुतः स भगवान् वाजिरूपधरो हरिः यजुस्य यातयामानि मुनये दात्प्रसादितः। श्रीसूर्यहृदयस्तोत्रम् व्यास उवाच अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरे ऋग्यजुःसामसम्भवे उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः ॐ खद्योताय च शान्ताय कारणत्रयहेतवे
निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परमं आपो ज्योतिरसोमृतं भूर्भुवस्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मिढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अंबिकापतये तुभ्यं उमायाः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यं आदित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तं आत्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमं प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजायतये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यं मृषैसङ्घैर्निषेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य वह्निं विधिवत् जुहुयाज्जातवेदसं ऋत्विक् पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। ॐ नमो भगवते आदित्यायाखिलजगताम् आत्मस्वरूपेण कालस्वरूपेण चतुर्विधभूतनिकायानां ब्रह्मादिस्तम्भपर्यन्तानाम् अंतर्हृदयेषु बहिरपि च आकाश इव उपाधिना व्यवधीयमानो भवानेक एव क्षणलव निमेषावयवोपचित संवत्सरगणेन अपामादान विसर्गाभ्याम् इमां लोकयात्राम् अनुवहति यदुहवाव विबुधर्षभं सवितरदस्तपत्यनुसवनम् अहरहः आम्नाय विधिनाम् उपतिष्ठमानानाम् अखिल दुरितं वृजन बीजावभर्जनं भगवतः समभिधीमहि तपनमण्डलं य इह वाव स्थिरचरनिकराणां निजनिकेतनानां मन इन्द्रियासुगणान् अनात्मनः स्वयमात्मा अंतर्यामी प्रचोदयति य एवेवं लोकम् अतिकरालं
वदनान्धकार संज्ञा जगरग्रह गिलितं मृतकमिव विचेतनम् अवलोक्य अनुकंपया परमकारुणिकः ईक्षयेव उत्थाप्य अहरहरनुसवनं श्रेयसी स्वधर्माख्यात्मावस्थाने प्रवर्तयति अवनिपतिरिव असाधूनां भयमुदीरयन्नटति परित आशापालेः तत्र तत्र कमलकोशाञ्जलिभिः उपहृतार्हणः अथः भगवन् तव चरणनलिनयुगलं त्रिभुवनगुरभिर्वन्दितम् अहम् आयातयामजुःकामः उपसरामीति एवं स्तुतः स भगवान् वाजिरूपधरो हरिः यजुस्य यातयामानि मुनये दात्प्रसादितः। श्रीसूर्यहृदयस्तोत्रम् व्यास उवाच अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरे ऋग्यजुः सामसंभवे उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परमं आपो ज्योतिरसोमृतं भूर्भुवस्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मिढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अंबिकापतये तुभ्यं उमायाः पतये नमः नमोस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यं आदित्याय नमोस्तु ते नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तं आत्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमं प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजायतये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यं मृषैसङ्घैर्निषेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य वह्निं विधिवत् जुहुयाज्जातवेदसं ऋत्विक् पुत्रोऽथ पत्नी वा
शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहूयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। ओम नमो भगवते आदित्यायाखिलजगताम् आत्मस्वरूपेण कालस्वरूपेण चतुर्विधभूतनिकायानां ब्रह्मादिस्तम्भपर्यन्तानाम् अन्तर्हृदयेषु बहिरपि च आकाश इव उपाधिना व्यवधीयमानो भवानेक एव क्षणलव निमेषावयवोपचित संवत्सरगणेन अपामादान विसर्गाभ्याम् इमां लोकयात्राम् अनुवहति। यदुहवाव विबुधर्षभं सवितरदस्तपत्यनुसवनम् अहरहः आम्नाय विधिनाम् उपतिष्ठमानानाम् अखिल दुरितं वृजन बीजावभर्जनं भगवतः समभिधीमहि तपनमण्डलं य इह वाव स्थिरचरनिकराणां निजनिकेतनानां मन इन्द्रियासुगणान् अनात्मनः स्वयमात्मा अन्तर्यामी प्रचोदयति। य एवेवं लोकम् अतिकराल वदनान्धकार संज्ञा जगरग्रह गिलितं मृतकमिव विचेतनम् अवलोक्य अनुकम्पया परमकारुणिकः ईक्षयेव उत्थाप्य अहरहरनुसवनं श्रेयसी स्वधर्माख्यात्मावस्थाने प्रवर्तयति। अवनिपतिरिव असाधूनां भयमुदीरयन्नटति परित आशापालेः तत्र तत्र कमलकोशाञ्जलिभिः उपहृतार्हणः। अथः भगवन् तव चरणनलिनयुगलं त्रिभुवनगुरभिर्वन्दितम् अहम् आयातयामजुः उपसरामीति। एवं स्तुतः स भगवान् वाजिरूपधरो हरिः यजुस्य यातयामानि मुनये दात्प्रसादितः। श्रीसूर्यहृदयस्तोत्रम् व्यास उवाच अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरे ऋग्यजुः सामसंभवे उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः। ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परमं आपो ज्योतिरसोमृतं भूर्भुवस्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मिढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अंबिकापतये तुभ्यं उमायाः पतये नमः नमोस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यं आदित्याय नमोस्तु ते
नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः। प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं। हिरण्मये गृहे गुप्तम् आत्मानं सर्वदेहिनां। नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं। विश्वं पशुपतिं भीमं नरनारी शरीरिणं। नमः सूर्याय रुद्राय भास्वते परमेष्ठिने। उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि। एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमं। प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम्। इदं पुत्राय शिष्याय धार्मिकाय द्विजायतये। प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं। सर्वपापप्रशमनं वेदसारसमुद्भवं। ब्राह्मणानां हितं पुण्यं मृषैसङ्घैर्निषेवितम्। अथागम्य गृहं विप्रः समाचम्य यथाविधि। प्रज्वाल्य वह्निं विधिवत् जुहुयाज्जातवेदसम्। ऋत्विक् पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः। प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि। पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः। अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। ॐ नमो भगवते आदित्यायाखिलजगताम् आत्मस्वरूपेण कालस्वरूपेण चतुर्विधभूतनिकायानां ब्रह्मादिस्तम्भपर्यन्तानाम् अन्तर्हृदयेषु बहिरपि च आकाश इव उपाधिना व्यवधीयमानो भवानेक एव क्षणलव निमेषावयवोपचित संवत्सरगणेन अपामादान विसर्गाभ्याम् इमां लोकयात्राम् अनुवहति। यदुहवाव विबुधर्षभं सवितरदस्तपत्यनुसवनम् अहरहः। आम्नाय विधिनाम् उपतिष्ठमानानाम् अखिल दुरितं वृजन बीजावभर्जनं भगवतः समभिधीमहि तपनमण्डलं। य इह वाव स्थिरचरनिकराणां निजनिकेतनानां मन इन्द्रियासुगणान् अनात्मनः स्वयमात्मा अन्तर्यामी प्रचोदयति। य एवेवं लोकम् अतिकराल वदनान्धकार संज्ञा जगरग्रह गिलितं मृतकमिव विचेतनम् अवलोक्य अनुकम्पया परमकारुणिकः ईक्षयेव उत्थाप्य अहरहरनुसवनं श्रेयसी स्वधर्माख्यात्मावस्थाने प्रवर्तयति। अवनिपतिरिव असाधूनां भयमुदीरयन्नटति। परित आशापालेः तत्र तत्र कमलकोशाञ्जलिभिः उपहृतार्हणः। अथः भगवन् तव चरणनलिनयुगलं त्रिभुवनगुरभिर्वन्दितम् अहम् आयातयामजुःकामः उपसरामीति। एवं स्तुतः स भगवान् वाजिरूपधरो हरिः यजुस्य यातयामानि मुनये दात्प्रसादितः। श्रीसूर्यहृदयस्तोत्रम्। व्यास उवाच अथोपतिष्ठेदादित्य मुदयन्तं समाहितः। मन्त्रैस्तु विविधैः सौरे ऋग्यजुःसामसम्भवे। उपस्थाय महायोगं देवदेवं दिवाकरं
कुर्वीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परमं आपो ज्योतिरसोऽमृतं भूर्भुवस्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोऽन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मिढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यं उमायाः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यं आदित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तं आत्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमं प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजायतये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यं मृषैषङ्घैर्निषेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य वह्निं विधिवत् जुहुयाज्जातवेदसं ऋत्विक् पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। ॐ नमो भगवते आदित्यायाखिल जगताम् आत्मस्वरूपेण कालस्वरूपेण चतुर्विधभूतनिकायानां ब्रह्मादिस्तम्भपर्यन्तानाम् अन्तर्हृदयेषु बहिरपि च आकाश इव उपाधिना व्यवधीयमानो भवानेक एव क्षणलव निमेषावयवोपचित संवत्सरगणेन अपामादान विसर्गाभ्याम् इमां लोकयात्राम् अनुवहति यदुहवाव विबुधर्षभं सवितरदस्तपत्यनुसवनम् अहरहः आम्नाय विधिनाम् उपतिष्ठमानानाम् अखिल दुरितं वृजन बीजावभर्जनं भगवतः समभिधीमहि तपनमण्डलं य इह वाव स्थिरचरनिकराणां निजनिकेतनानां मन इन्द्रियासुगणान् अनात्मनः
स्वयमात्मा अंतर्यामी प्रचोदयति य एवेवं लोकम् अतिकराल वदनांधकार संज्ञा जगरग्रह गिलितं मृतकमिव विचेतनम् अवलोक्य अनुकंपया परमकारुणिकः ईक्षयेव उत्थाप्य अहरहरनुसवनं श्रेयसी स्वधर्माख्यात्मावस्थाने प्रवर्तयति अवनिपतिरिव असाधूनां भयमुदीरयन्नटति परित आशापालेः तत्र तत्र कमलकोशाञ्जलिभिः उपहृतार्हणः अथः भगवन् तव चरणनलिनयुगलं त्रिभुवनगुरभिर्वन्दितम् अहम् आयातयामजुःकामः उपसरामीति एवं स्तुतः स भगवान् वाजिरूपधरो हरिः यजुस्य यातयामानि मुनये दात्प्रसादितः। श्रीसूर्यहृदयस्तोत्रम् व्यास उवाच अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरे ऋग्यजुः सामसंभवैः उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परमं आपो ज्योतिरसोमृतं भूर्भुवस्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मिढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अंबिकापतये तुभ्यं उमायाः पतये नमः नमोस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यं आदित्याय नमोस्तु ते नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तं आत्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमं प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजायतये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यं मृषैषङ्घैर्निषेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि
प्रज्वाल्य वह्निं विधिवत् जुहुयाज्जातवेदसम् ऋत्विक् पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। ओम नमो भगवते आदित्याय अखिल जगताम् आत्मस्वरूपेण कालस्वरूपेण चतुर्विध भूत निकायानां ब्रह्मादिस्तंभ पर्यन्तानाम् अंतर्हृदयेषु बहिरपि च आकाश इव उपाधिना व्यवधीयमानो भवानेक एव क्षणलव निमेषावयवोपचित संवत्सरगणेन अपामादान विसर्गाभ्याम् इमां लोकयात्राम् अनुवहति यदुहवाव विबुधर्षभं सवितरदस्तपत्यनुसवनम् अहरहः आम्नाय विधिनाम् उपतिष्ठमानानाम् अखिल दुरितं वृजन बीजावभर्जनं भगवतः समभिधीमहि तपनमण्डलं य इह वाव स्थिरचरनिकराणां निजनिकेतनानां मन इन्द्रियासुगणान् अनात्मनः स्वयमात्मा अंतर्यामी प्रचोदयति य एवेवं लोकम् अतिकराल वदनान्धकार संज्ञा जगरग्रह गिलितं मृतकमिव विचेतनम् अवलोक्य अनुकम्पया परमकारुणिकः ईक्षयेव उत्थाप्य अहरहरनुसवनं श्रेयसी स्वधर्माख्यात्मावस्थाने प्रवर्तयति अवनिपतिरिव असाधूनां भयमुदीरयन्नटति परित आशापालेः तत्र तत्र कमलकोशाञ्जलिभिः उपहृतार्हणः अथः भगवन् तव चरणनलिनयुगलं त्रिभुवनगुरभिर्वन्दितम् अहम् आयातयामजुःकामः उपसरामीति एवं स्तुतः स भगवान् वाजिरूपधरो हरिः यजुस्य यातयामानि मुनये दात्प्रसादितः। श्री सूर्यहृदयस्तोत्रम् व्यास उवाच अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मंत्रैस्तु विविधैः सौरे ऋग्यजुः संभवे उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परमं आपो ज्योतिरसोमृतं भूर्भुवस्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मिढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अंबिकापतये तुभ्यं उमायाः पतये नमः नमोस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय
सहस्राक्षाय ते नमः। नमो हंसाय ते नित्यम् आदित्याय नमोऽस्तु ते। नमस्ते वज्रहस्ताय त्र्यम्बकाय नमो नमः। प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं। हिरण्मये गृहे गुप्तम् आत्मानं सर्वदेहिनां। नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं। विश्वं पशुपतिं भीमं नरनारी शरीरिणं। नमः सूर्याय रुद्राय भास्वते परमेष्ठिने। उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि। एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमं। प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम्। इदं पुत्राय शिष्याय धार्मिकाय द्विजायतये। प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं। सर्वपापप्रशमनं वेदसारसमुद्भवम्। ब्राह्मणानां हितं पुण्यं मृषैसङ्घैर्निषेवितम्। अथागम्य गृहं विप्रः समाचम्य यथाविधि। प्रज्वाल्य वह्निं विधिवत् जुहुयाज्जातवेदसम्। ऋत्विक्पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः। प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि। पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः। अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। ॐ नमो भगवते आदित्यायाखिल जगताम् आत्मस्वरूपेण कालस्वरूपेण चतुर्विधभूतनिकायानां ब्रह्मादिस्तम्भपर्यन्तानाम् अन्तर्हृदयेषु बहिरपि च आकाश इव उपाधिना व्यवधीयमानो भवानेक एव। क्षणलव निमेषावयवोपचित संवत्सरगणेन अपामादान विसर्गाभ्याम् इमां लोकयात्राम् अनुवहति। यदुहवाव विबुधर्षभं सवितरदस्तपत्यनुसवनम् अहरहः। आम्नाय विधिनाम् उपतिष्ठमानानाम् अखिल दुरितं वृजन बीजावभर्जनं भगवतः समभिधीमहि। तपनमण्डलं य इह वाव स्थिरचरनिकराणां निजनिकेतनानां मन इन्द्रियासुगणान् अनात्मनः स्वयमात्मा अन्तर्यामी प्रचोदयति। य एवेवं लोकम् अतिकराल वदनान्धकार संज्ञा जगरग्रह गिलितं मृतकमिव विचेतनम् अवलोक्य अनुकम्पया परमकारुणिकः ईक्षयेव उत्थाप्य अहरहरनुसवनं श्रेयसी स्वधर्माख्यात्मावस्थाने प्रवर्तयति। अवनिपतिरिव असाधूनां भयमुदीरयन्नटति। परित आशापालैः तत्र तत्र कमलकोशाञ्जलिभिः उपहृतार्हणः। अथः भगवन् तव चरणनलिनयुगलं त्रिभुवनगुरभिर्वन्दितम् अहम् आयातयामजुः-कामः उपसरामीति। एवं स्तुतः स भगवान् वाजिरूपधरो हरिः यजुस्य यातयामानि मुनये दात्प्रसादितः। श्रीसूर्यहृदयस्तोत्रम् व्यास उवाच अथोपतिष्ठेदादित्य मुदयन्तं समाहितः। मन्त्रैस्तु विविधैः सौरे
ऋग्यजुःसामसंभवेः उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परमं आपो ज्योतिरसोमृतं भूर्भुवस्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मिढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अंबिकापतये तुभ्यं उमायाः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यं आदित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तं आत्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमं प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजायतये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं ब्राह्मणानां हितं पुण्यं मृषैसङ्घैर्निषेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य वह्निं विधिवत् जुहुयाज्जातवेदसं ऋत्विक्पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः। ॐ नमो भगवते आदित्यायाखिलजगताम् आत्मस्वरूपेण कालस्वरूपेण चतुर्विधभूतनिकायानां ब्रह्मादिस्तम्भपर्यन्तानाम् अंतर्हृदयेषु बहिरपि च आकाश इव उपाधिना व्यवधीयमानो भवानेक एव षण्णव निमेषावयवोपचित संवत्सरगणेन अपामादान विसर्गाभ्याम् इमां लोकयात्राम् अनुवहति यदुहवाव विबुधर्षभं सवितरदस्तपत्यनुसवनम् अहरहः आम्नाय विधिनाम् उपतिष्ठमानानाम् अखिल दुरितं वृजन बीजावभर्जनं भगवतः समभिधीमहि
तपनमण्डलं य इह वाव स्थिरचरनिकराणां निजनिकेतनानां मन इन्द्रियासुगणान् अनात्मनः स्वयमात्मा अन्तर्यामी प्रचोदयति य एवेवं लोकम् अतिकराल वदनान्धकार संज्ञा जगरग्रह गिलितं मृतकमिव विचेतनम् अवलोक्य अनुकम्पया परमकारुणिकः ईक्षयेव उत्थाप्य अहरहरनुसवनं श्रेयसी स्वधर्माख्यात्मावस्थाने प्रवर्तयति अवनिपतिरिव असाधूनां भयमुदीरयन्नटति परित आशापालैः तत्र तत्र कमलकोशाञ्जलिभिः उपहृतार्हणः अथः भगवन् तव चरणनलिनयुगलं त्रिभुवनगुरभिर्वन्दितम् अहम् आयातयामजुः उपसरामीति एवं स्तुतः स भगवान् वाजिरूपधरो हरिः यजुस्य यातयामानि मुनये दात्प्रसादितः। श्रीसूर्यहृदयस्तोत्रं व्यास उवाच अथोपतिष्ठेदादित्य मुदयन्तं समाहितः मन्त्रैस्तु विविधैः सौरे ऋग्यजुः सामसंभवे उपस्थाय महायोगं देवदेवं दिवाकरं कुर्वीत प्रणतिं भूमौ मूर्ध्ना तेनैव मन्त्रतः ॐ खद्योताय च शान्ताय कारणत्रयहेतवे निवेदयामि चात्मानं नमस्ते ज्ञानरूपिणे नमस्ते घृणिने तुभ्यं सूर्याय ब्रह्मरूपिणे त्वमेव ब्रह्म परमं आपो ज्योतिरसोमृतं भूर्भुवस्वस्त्वमोङ्कारः सर्वरुद्रः सनातनः पुरुषः सन्महोन्तस्थं प्रणमामि कपर्दिनं त्वमेव विश्वं बहुधा जातयज्जायते च यत् नमो रुद्राय सूर्याय त्वामहं शरणं गतः प्रचेतसे नमस्तुभ्यं नमो मिढुष्टमायते नमो नमस्ते रुद्राय त्वामहं शरणं गतः हिरण्यबाहवे तुभ्यं हिरण्यपतये नमः अम्बिकापतये तुभ्यं उमायाः पतये नमः नमोऽस्तु नीलग्रीवाय नमस्तुभ्यं पिनाकिने विलोहिताय भर्गाय सहस्राक्षाय ते नमः नमो हंसाय ते नित्यं आदित्याय नमोऽस्तु ते नमस्ते वज्रहस्ताय त्र्यंबकाय नमो नमः प्रपद्ये त्वां विरूपाक्षं महान्तं परमेश्वरं हिरण्मये गृहे गुप्तं आत्मानं सर्वदेहिनां नमस्यामि परं ज्योतिर्ब्रह्माणं त्वां परां गतिं विश्वं पशुपतिं भीमं नरनारी शरीरिणं नमः सूर्याय रुद्राय भास्वते परमेष्ठिने उग्राय सर्वभक्षाय त्वां प्रपद्ये सदैव हि एतद्वै सूर्यहृदयं जप्त्वास्तवमनुत्तमं प्रातः कालेऽथ मध्याह्ने नमस्कुर्याद्दिवाकरम् इदं पुत्राय शिष्याय धार्मिकाय द्विजायतये प्रदेयं सूर्यहृदयं ब्रह्मणा तु प्रदर्शितं सर्वपापप्रशमनं वेदसारसमुद्भवं
ब्राह्मणानां हितं पुण्यं मृषैसङ्घैर्निषेवितम् अथागम्य गृहं विप्रः समाचम्य यथाविधि प्रज्वाल्य वह्निं विधिवत् जुहुयाज्जातवेदसम् ऋत्विक् पुत्रोऽथ पत्नी वा शिष्यो वापि सहोदरः प्राप्यानुज्ञां विशेषेण जुहुयुर्वा यथाविधि पवित्रपाणिः पूतात्मा शुक्लाम्बरधरः शुचिः अनन्यमानसो वह्निं जुहुयात् संयतेन्द्रियः।